ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः चरमः सद्विशेषाणाम् अनेको संयुधः सदा परमाणुसविज्ञेयो नृणामैक्यभ्रमो यतः सत एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परममहान् विशेषो निरन्तरः एवं कालोऽप्यनुमित सौक्ष्म्ये सौस्थौये च सत्तमं संस्थानभुक्त्या भगवान् व्यक्तो व्यक्तभुग्विभुः सकालः परमाणुर्वै यो भुङ्क्ते परमाणुदां सदो विशेषभुग्यस्तु सकालः परमो महान् अणुर्द्वौ परमाणुः स्यात् त्रसरेणुस्त्रय स्मृतः जालार्करश्म्यवगत खमेवानुपतन्नगाद त्रसरेणुत्रिकं भुङ्क्ते यकालः सत्त्रिकुटि स्मृतः शतभागस्तु वेद स्यात् तैस्त्रिभिस्तूलभस्मृतः निशेमस्त्रिलभो ज्ञेय आम्नादस्ते त्रयक्षणः क्षणान् पञ्चविदुः काष्ठां लघुता दश पञ्चभ्यः लघूनि वै समात्नाद दश पञ्चच्च नाडिका ते द्वे मुहूर्तप्रहरः षड्याम सप्तवानृणां द्वादशार्धः फलोन्मानं चतुर्भिश्चतुरङ्गुलैः स्वर्णमाशैकृतच्छिद्रं यावत् प्रस्थजलप्लुतं यामाश्चत्वारो मर्त्यानामकनि उभे पक्षपञ्चदशाकानि शुक्लकृष्णश्च मानद तयो समुच्चयो मासक पितॄणां तदहन्निशं द्वौ तावृतुः षडयनं दक्षिणं चोत्तरं दिवि अयने चाकनी प्राहुर्वत्सरो द्वादश स्मृतः संवत्सरः शतं नृणां परमायुर्निरूपितं ग्रहर्क्षताराचक्रस्थः परमाण्वादिना जगत् संवत्सरावसानेन पर्येत्य निमिषो विभुः संवत्सर परिवत्सर इडावत्सर एव च अनुवत्सरो वत्सरश्च विदुरैवं प्रभाष्यते यः सूर्यशक्तिमुरुधोर्ज्वसयन् स्वशक्त्यां पुंसो भ्रमायदि विदावदि भूतभेदः कालाख्यया गुणमयं क्रतुभिर्वितन्वं तस्मै बलिं हरद वत्सर पञ्चकाय विदुर उवाच पितृदेव मनुष्याणाम् आयुः परमिदं स्मृतं परेषां गतिमाचक्ष्व ये स्युः कल्पात् बहिर्विदः भगवान् वेदकालस्य गतिं भगवदो ननु विश्वं विचक्षते धीरा योगराधेन चक्षुषा मैत्रेय उवाच कृतं त्रेता द्वापरं च कलिश्चेदि चतुर्युगम् दिवै द्वादशभिर्वर्षै सावधानं निरूपितं चत्वारि त्रीणि द्वे चैकं कृदादिषु यथाक्रमं संख्यादानि सहस्राणि द्विगुणानि शतानि च सन्ध्यांशयोरन्तरेण यकालशतसंख्ययोः ते तमेवाहुर्युगं तज्जा तयत्र धर्मो विधीयते धर्मश्चतुर्पान् मनुजान् कृते समनुवर्तते स एवान्येष्वधर्मेण व्येदिपाधेन वर्ततां त्रिलोक्यायुगसाहस्रं बहिरा ब्रह्मणो दिनं तावत्येव निशाताद यन्निमीलति विश्वस्य निशावसान आरब्धो लोककल्पोऽनुवर्तते यावदिरं भगवतो मनुन्भुञ्ज दुर्जजा स्वं स्वं कालं मनुर्भुङ्क्ते साधिगां ह्येकसप्ततिं मन्वन्तरेषु मनवत्स ध्वंस्या ऋषयः सुराः भवन्ति चैव युगल्पर् सुरेश्चानुयेच्छ तान् एष दैनन्दिनः सर्गो भ्रामस्त्रैलोक्यवर्तनः तिर्यङ् नृपितृदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् भिम्रस्तत्त्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वम् अवत्युदितपौरुषः तमो मात्रामुपादाय प्रतिसंवृद्ध विक्रमः कालेनानुगदाशेष आस्ते तूष्णीं दिनात्यये
तमेवान्वपदीयन्ते लोका भूरादयस्त्रयः निशायामनुवृत्तायां निर्मुक्तः शशिभास्करं त्रिलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्निनां यन्त्युष्मणामहिर्लोका जनं भृग्वादयोर्दिदाः तावत् त्रिभुवनं सद्यक कल्पान्दैस्थिरसिन्धवः प्लावयुन्द्युष्कडोडोप चण्डवातेरितोर्मयक अन्धः स तस्मिन् सलिल आस्ते नन्दासनो हरिः योगनिद्रानिमीलाक्षः स्तूयमानो जनालयैः एवं विधैरहोरात्रैः कालगत्योपलक्षितैः अभक्षितमिवास्यापि परमायुर्वयशदं यदर्धमायुष्यस्तस्य परार्धमभिधीयते पूर्वपरार्थोपक्रान्तो ह्यपरोऽद्य प्रवर्तते पूर्वस्यादौ परार्धसौ ब्राह्मो नाम महानुभूत् कल्पो यत्राभवद्ब्रह्म शब्दब्रह्मेदियं विदुः तस्यैव चान्दे कल्पो भूद्यं पात्मभजिच्छद यदर्थेर्नाभिसरस आसीलोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्याभिभारत वराक इति विख्यातो यत्रासीत् सुकरो हरिः कालोऽयं द्विपरार्थाख्यो निमेष उपचर्यते अव्याकृतस्यानन्दस्य अनादिर्जगदात्मनः कालोऽयं परमाण्वादिर्द्विपरार्थान्त ईश्वरः नैवेशितुं प्रभुर्भूम्न ईश्वरो धाममानिनां विकारैः सहितो युक्तैर्विशेषादिभिरावृतः आण्डकोशो बहिरयं पश्चाशत्कोटिविस्तृतः दशोत्तराधिकैत्यत्र प्रविष्टः परमाणुवत् लक्ष्यतेऽन्तर्गताश्चान्ये कोडीशो ह्यण्डराशयः तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकादशोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।